प्रधानमंत्री नरेंद्र मोदी फ्रांस देशस्य सफलां यात्रां सम्पाद्य संयुक्त अरब अमीरात देशं प्रति प्रस्थितः। शीर्ष नेतृभिः समं द्विपक्षीय सहयोग समेधनाय चर्चां करिष्यत्यसौ। प्रधानमन्त्रिणः मोदिनः सम्माने फ्रांस देशस्य राष्ट्रपतिः रात्रिभोजायोजनं कृतवान्। नेतृद्वयेन भारत फ्रांस मित्रता प्रशंसिता। उभौ नेतारौ भारत फ्रांस सीईओ फोरम इत्येतस्मिन् मञ्चोपवेशने अपि सहभागितां कृतवन्तौ। व्यापारक्षेत्रे द्विपक्षीय सहयोगे जायमानं प्रगतिम् अपि अवलम्ब्य प्रसन्नतां प्रकटितवन्तौ। प्रधानमंत्री मोदी फ्रांस राष्ट्रपति मैक्रोन च समन्वित वक्तव्ये भारत फ्रांस संबंधानां दृढ़तायां बलं प्रदत्तवन्तौ। प्रधानमंत्री उक्तवान् रक्षा सहयोगः अस्माकं संबंधानाम् अस्ति सुदृढः स्तम्भः। फ्रांस देशस्य प्रसिद्धाः गणमान्याः प्रधानमन्त्रिणं मिलितवन्तः। देहल्याः जलौघ प्रभावितेषु क्षेत्रेषु सहायोद्धारकार्याणि प्रवर्तमानानि। उपराज्यपालेन स्वयम् उपेत्य सहायताभियानं समीक्षितम्। सहायताभियाने भारतीयसेना अपि सजवं संलग्ना। देहली भाजपादलकार्यकर्तारोपि जलौघ पीडितानां सहायतायै समाचरन्ति कार्याणि। क्रिकेट स्पर्धायां रविचन्द्रन अश्विनस्य अद्भुतं प्रदर्शनं। क्रीडायाः प्रथम निकष स्पर्धायां द्वयोः कन्दुकक्षेपबलेन भारतेन वेस्ट इण्डीज दलम् 140 धावनाङ्कैः पराभूतम्। क्रीडायाः द्वितीयपाल्याम् अश्विनः 7 क्रीडकान् क्रीडातः बहिः कृतवान्। शतकवीरः यशस्वी जायसवालः क्रीडानायकः संवृत्तः। अभिवादे अयमहमस्मि तेजस। अत्र भवतां प्रियाणां प्रेक्षकाणां हार्दिकम् अभिनन्दनम्। एतस्मिन् डीडी न्यूज वार्ता प्रसारणे अथेदानीं वार्ताः विस्तरेण। प्रधानमन्त्री नरेंद्र मोदी फ्रांस देशस्य सफलां यात्रां सम्पाद्य संयुक्त अरब अमीरात देशं प्रति प्रस्थितः। अद्य प्रधानमन्त्री तत्र संयुक्त अरब अमीरातस्य शीर्ष नेतृभिः समं मेलनं समाचरिष्यति। प्रधानमन्त्री संयुक्त अरब अमीरातस्य राष्ट्रपतिना शेख मोहम्मद बिन जायद अल नाहयान इत्यनेन सह द्विपक्षीय सहयोग समेधनाय चर्चां करिष्यति। एषा प्रधानमन्त्रिणः यात्रा भारत संयुक्त अरब अमीरातयोः मध्ये मित्रतापरके मार्गे महत्वपूर्णा अस्ति इति कथ्यते बुधैः। संयुक्त अरब अमीरात यात्राकाले प्रधानमन्त्रिणः मोदिनः स्वागताय समुत्सकेषु तत्र स्थितेषु भारतीयेषु महान् उत्साहः लक्षितः। विश्व मलयाली परिषद उपाध्यक्षः चार्ल्स पॉल इत्यसौ प्रधानमन्त्रिणः यात्रायै हार्दिकं स्वागतम् अकरोत्। सः अवदत् यदि एतद्धि गौरवपूर्णं क्षणं भविष्यति यदा प्रधानमन्त्री मोदी संयुक्त अरब अमीरात देशं प्राप्स्यति। फ्रांस देशस्य राष्ट्रपतिः इमैनुएल मैक्रोन इत्येषः पेरिस नगरस्य लौवरे सङ्ग्रहालये प्रधानमन्त्रिणः मोदिनः सम्माने रात्रिभोजनम् आयोजितवान्। तत्र फ्रांस देशस्य राष्ट्रपतिः अथ प्रथमा महिला ब्रिगेड मैक्रोन इत्येषा अपि प्रधानमन्त्रिणः मोदिनः स्वागतं कृतवन्तौ। अत्रावसरे प्रधानमन्त्री मोदी उक्तवान् यत् गतेषु 25 वर्षेषु जगत् अनेकानि समाह्वानानि सम्मुखीकृतवत् परं फ्रांस भारतयोर्मित्रता विच्छिन्ना। प्रधानमन्त्री उक्तवान् यत् न केवलं देशानां कल्याणम् उद्दिश्य प्रत्युत विश्वशान्तिसुरक्षायामपि देशद्वयस्य योगदानं वर्तते। आवयोः सहभागिता विश्वकल्याणाय एका शक्तिरूपा इति। विदेशसचिवः विनयमोहनः क्वात्रा एकस्यां संवाददातृवार्तायाम् उक्तवान् यत् प्रधानमन्त्री मोदी फ्रांस यात्राकाले अभूतपूर्वविधिना सम्मानितः। भारत फ्रांस देशयोर्मध्ये विभिन्नक्षेत्रेषु सहयोगाय संसिद्धसहमतिं चर्चयन् विदेशसचिवः अवादीत् यत् उभयदेशाभ्याम् एतदर्थं विस्तृतरूपरेखा सज्जता। सहैव तेन अभिहितं यत् उभयदेशाभ्यां सुरक्षा सम्प्रभुता क्षेत्रे सहयोगस्य विवरणं सज्जितम्।
for security and sovereignty. It takes a very, I would say, comprehensive approach to how India and France would approach their partnership in the space of security and sovereignty. It doesn't look at individual transactions. It doesn't even look at individual segments of it, but it looks at security in the widest possible perspective, reduces it into what specific things could be achieved by the two countries. विदेश सचिवः विज्ञापितवान् यद् विज्ञान तकनीकी अकादमिक सहयोगेषु अपि उभयोर्देशयोः मध्ये सहमतिः सञ्जाता। एतद्विषये अपि उभाभ्यां देशाभ्यां विस्तृतरूपरेखा निर्मिता अस्ति। तेनाभिहितं यद् उभयदेशौ समस्तक्षेत्रेषु सहयोगसंवर्धनं दिशि कार्यं कुरुतः। Zoom in into the specific key strategic elements of the relationship in Horizon 2047. We also have a roadmap for India-France partnership in the Indo-Pacific, which, as I said, focuses entirely on a set of collaborative engagements that India and France could undertake in the area, in the entire geography of Indo-Pacific moving forward. फ्रांस देशस्य राष्ट्रपति इमैनुअल मैक्रोन् इत्यसौ प्रधानमन्त्रिणः नरेन्द्रमोदिनः फ्रांस देशस्य राष्ट्रीय दिवसावसरे विशिष्टातिथित्वेन उपस्थातुं गौरवपूर्णं क्षणम् उक्तवान्। सः भारत फ्रांस देशयोः प्रगाढसम्बन्धकारणात् लोकतन्त्रसमानतायाः बन्धुत्वस्य च सन्धिमूल्यानि अपि विज्ञापितवान्। रणनीतिपरसन्धेः 25 वर्षेषु प्रधानमन्त्री फ्रांस देशं स्वाभाविकं सन्धिजम् उक्तवान्। अथापि नवीकरणीयोर्जा, ग्रीन हाइड्रोजन, आर्टिफिशियल इंटेलिजेंसी, सेमीकंडक्टर, साइबर, डिजिटल तकनीक इत्यादि क्षेत्रेषु अग्रे वर्धनाय प्रबलतया प्राह। हमारी डिफेंस स्पेस एजेंसीज के बीच सहयोग बढ़ाने की संभावनाएं हैं। फ्रांस की कंपनियों द्वारा एमआरओ फैसिलिटीज, स्पेयर पार्ट्स, हेलीकॉप्टर के लिए इंजन का प्रोडक्शन भी भारत में किए जाने पर हम आगे बढ़ रहे हैं। हम इसमें हमारे सहयोग को और सशक्त करने पर बल देंगे। सिविल न्यूक्लियर क्षेत्र में सहयोग को आगे बढ़ाते हुए हम स्मॉल एंड एडवांस मॉड्यूलर रिएक्टर्स में सहयोग की संभावना पर चर्चा करेंगे। यमुनायां जलौघान्ते देहली स्थितिः अभद्रा वर्तते। यद्यपि यमुनायाः जलस्तरं किञ्चित् क्षीयते, अथापि संकटं पुनरावर्तते एव। रक्तप्राचीरात् ITO, यमुना बाजार, लोहा पुल इत्येतत् समेत्य विभिन्नभागेषु जलप्लावनम् आवर्तते। स्थित्याः संघर्षाय देहल्याः उपराज्यपालः VK सक्सेना ITO सहित विभिन्न क्षेत्रेषु यमुनां गतवान्। एतदर्थं सेना, NDRF, देहली जल बोर्ड, सिंचन जलौघ विभाग सहितं देहली प्रशासनस्य अन्य विभागाः अपि मिलित्वा युद्धस्तरे कार्यं कुर्वन्ति। अथापि मौसम विभागः उक्तवान् अद्य देहल्यै रक्तसूचना वर्तते। G20 समूहस्य वित्तमन्त्रीणां केन्द्रीय बैंकानाम् अध्यक्षाणाम् उपवेशनात् प्राक् फाइनेंस ट्रैक इत्येतस्य 8 कार्यकारी समूहस्य गतिविधिषु अन्तिम प्रारूप प्रतिवेदनस्य सज्जतायै गान्धीनगरे सम्मेलनं समारब्धम्। अत्रोपवेशने भारतस्य G20 समूहस्य अध्यक्षतायाः फाइनेंस ट्रैक इत्येतस्य 5 प्रमुख प्राथमिकतासु ध्यानम् अवधार्यते। अत्र उपवेशने वैश्विक कार्यव्यवस्था विषये अन्ताराष्ट्रिय वित्तीयाधारभूत संरचना सम्बद्धेषु अनेकेषु प्रकरणेषु चर्चा भविष्यति। अवधेयं यत् द्विदिनान्तरं FMBC जीत्ये तस्य समूहस्य मन्त्रणा आयोजयिष्यति। अत्र G20 समूहस्य वित्तमन्त्रिणः केन्द्रीय बैंकाध्यक्षान् च समेत्य 500 प्रतिनिधयः प्रतिभागितां करिष्यन्ति। नवदेहल्याः क्रिएटिव इकोनॉमिक फोरम इत्येतद्वारा एकस्य कार्यक्रमस्य आयोजनं सम्पन्नम्। एतत्काले देशस्य संस्कृतविधा अनेकेषां प्रथितानाम् उपस्थितिरभवत्। क्रिएटिव इकोनॉमिक फोरम इत्येतदन्तर्गतम् एकस्य पुस्तकस्यापि विमोचनम् अभवत्। अत्र सहैव अनेके विद्वांसः सम्मानिताः।
गुरुग्रामापराध साइबर सुरक्षाञ्च अवलम्ब्य आयोजितस्य G20 समूह सम्मेलनस्य द्वितीये अन्तिमे च दिवसे कृत्रिम बुद्धिमत्ता क्रिप्टोकरेन्सी आपराधिक समाह्वान विषयेषु 3 प्रविधसत्राणि आयोजितानि, यत्र प्रतिभागिनः सविस्तरं चर्चां कृतवन्तः। केन्द्रीयमन्त्री अश्विनी वैष्णवः सम्मेलनस्य समापनसत्रं सम्बोधितवान्। सर्बिया देशस्य प्रसिद्धः टेनिस् क्रीडकः नोवाक जोकोविच इत्यसौ विम्बल्डन् ओपन इत्येतस्याः स्पर्धायाः अन्तिमचक्रे स्थानं कृतवान्। असौ पुरुषैकलवर्गस्य प्रथमे उपान्त्यचक्रीयद्वन्द्वे इटली देशस्य यानिक सिनर इत्यमुं पराजितवान्। वर्तमानः शीर्षस्तरीयः क्रीडकः जोकोविच इत्यसौ नवमवारम् एतत् स्पर्धायाः अन्तिमनिर्णायकचक्रे प्राप्तो वर्तते। अथापि जोकोविच 35 वारं ग्रैण्ड स्लैम इत्येतस्याः अन्तिमे चक्रे स्वं स्थानं संसिद्धवान्। अधुना सः 8मवारं विम्बल्डन् स्पर्धाविजयात् एकं पदं दूरमस्ति। वीक्षकाः, संस्कृत साप्ताहिकी इति वार्तावली कार्यक्रमः अद्य सायं 6:30 प्रसारयिष्यते। कार्यक्रमस्य पुनः प्रसारणं च श्वः प्रातः 7:30 कर्णगोचरी कर्तुं शक्नुवन्ति भवन्तः। यह पहली विश्व की स्किल यूनिवर्सिटी है जहाँ पे स्किल्स सिखाई जाती हैं। विश्वविद्यालय का फोकस उनके अपने रोजगार को शुरू करने पर भी है। संस्कृत तो वैसे भी साइंटिफिक लैंग्वेज है, अगर कोई संस्कृत सीखेगा तो उसकी जो मेंटल न्यूरोनल क्लस्टर्स हैं वो इस प्रकार के डेवलप हो जाते हैं, जो साइंस कहता है, जो रिसर्च कहता है कि वो बहुत सारी चीज़ों में अडेप्टेबल हो जाता है। वार्तावली कार्यक्रमेण भाषायाः रक्षा भवति, संस्कृतेः अपि रक्षा भवति। एतद् वार्तासंस्करणम् इदानीं सम्पद्यते। अभिनवाभिर्वार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।